अत्र सांख्यिकं कुटुम्बवर्गे 35 मातरः पितरः च माता पिता मळिने 35 अपि च 52 52 बालकाः अत्र सन्ति। इदानीम् उपरि अन्यः वर्गः चलति, कोई कार्यक्रम अत्यारे चाले छे तेमनो अत्यारे ते उपर छे पण तेमना माता पिता अत्यारे उपस्थित अहींया आगळ छे। आहत्य 87 कुटुम्बवर्गे जनाः सन्ति। आहत्य केवलं छात्राणां संख्यां चिन्तयामः तर्हि 68 अधिक 200 268 शिक्षार्थिनः अत्र उपस्थिताः सन्ति। केवलं शिक्षार्थी न, एतेषां पाठनाय शिक्षकाः अपि अपेक्षिताः भवन्ति। तदर्थम् अत्र आहत्य 33 शिक्षकाः उपस्थिताः सन्ति। तेषाम् आदिनं प्रभाततः रात्रिपर्यन्तं पाठनस्य व्यवस्थां चिन्तयन्तः सन्ति। परन्तु मूलः आधारः तु प्रबन्धनं व्यवस्थापनम् एव। शिक्षकाः पाठयन्ति, शिक्षार्थिनः पठन्ति, परन्तु एतेषां सर्वाः व्यवस्थाः चिन्तनीयाः। मुख्यः प्रश्नः, मुख्यः विषयः। तदर्थम् अत्र 35 प्रबन्धकाः अपि सन्ति। જેમને સંસ્કૃત સાથે કોઈ લેવા દેવા નથી તેવા કેટલાક પ્રબંધકો પણ અહીંયા આગળ આવેલા છે। સંસ્કૃત શીખતા વિદ્યાર્થીઓ પણ પ્રબંધક તરીકે આવ્યા છે। પાણીની વ્યવસ્થા, ભોજનની વ્યવસ્થા, નિવાસની વ્યવસ્થા, સવારે વિદ્યાર્થીઓ ઉઠે તે પહેલાં ઉઠી જવાનું ને જ્યારે સૂઈ જાય પછી સૂવાનું તથા તેષાં ક્રમઃ અતઃ महत् सहयोगं प्रबन्धकाः दत्तवन्तः। अतः एतादृशः प्रबन्धकाः अपि वर्गे उपस्थिताः आसन्। एतत् सर्वम् अस्ति, परन्तु यदि परिसरः यदि उत्तमः न स्यात्, परिसरस्य व्यवस्था उत्तमा न स्यात् तर्हि एतत् सर्वम् अपि सम्यक् रूपेण चलितुं न शक्नोति। श्री स्वामिनारायण संस्कृतां गुरुकुलस्य महान् सहयोगः अस्माभिः प्राप्तः अस्ति। सम्यक् निवासव्यवस्था, सम्यक् भोजनशाला, अत्युत्तमा भोजनशाला, अत्युत्तमं स्वादिष्टं भोजनं, प्रतिदिनं नूतनं किमपि किमपि मधुरम् अपि मिलति। उष्णताकालः अस्ति अतः प्रतिदिनं द्विवारं तक्रं सर्वं ध्यानेन एते अत्रत्याः कर्मचारिणः अपि कार्यं कुर्वन्तः सन्ति। लघु लघु विषयेषु अत्रत्याः स्वामिनः अपि ध्यानं यच्छन्तः सन्ति। कदाचित् कोऽपि रुग्णः भवति तर्हि रात्रौ यदा मेलितुं गच्छामः तदा ज्ञात्वा वदति, एकः बालकः वा युवकः रुग्णः जातः, तस्य उपचारः कारितः न वा। अतः एकमेकं लघु वस्तु चिन्तनम् अपि अत्रत्य स्वामिनः कुर्वन्ति। अतः तेषामपि महान् सहयोगः अस्माभिः प्राप्तः अस्ति। अत्र उपस्थिताः केवलं न संस्कृतछात्राः, अत्र बहवः गृहिण्यः, हाउसवाइफ् गृहिण्यः सन्ति, बालकान् पालयन्ति। शिक्षकाः, प्राध्यापकाः, वैज्ञानिकः अपि अत्र एकः अस्ति, निवृत्ताः ज्येष्ठाः अपि सन्ति। अतः यदि वृत्तिविषयकं पश्यामः तर्हि सर्वेपि अत्र जनाः सन्ति। केवलं वृत्तिविषयकं न, जाति, पन्थ, वयः सर्वमपि चिन्तयामः तर्हि अत्र विविधतामे एकता इति अत्र वयं द्रष्टुं शक्नुमः। दिनचरी वदामः, दिनचर्याः विषये वार्तालापं करोमि तर्हि प्रभाते 5:30तः विविधानि सत्राणि जायमानानि भवन्ति। योगासनं यदा भवन्तः लघुनाटिकां दृष्टवन्तः तथैव संक्षेपेण समापयामि तर्हि लघुनाटिकायां दृष्टवन्तः तथैव दिनचर्यां प्रभाते प्रातस्मरणं, योगासनं, ततः स्नानादिकं भवति, अनन्तरं विविधानि सत्राणि जायमानानि भवन्ति। मध्याह्ने विरामः, अनन्तरं पुनः सायङ्काले पठनस्य आरम्भः। रात्रौ 10:30 10:30 वागे शयनं भवति। अत्र सततं पठनं भवति। अत्र शिबिरचालने ये आगतवन्तः तेषां प्रात्यक्षिकपाठनव्यवस्था, मैक्रो टीचिंग प्लानिंग इति वयं वदामः, तत् अत्रत्य गुरुकुलस्य छात्राणां वेकेशन् बेच् चलति। तो तैः छात्रैः सह एते कार्यं कृतवन्तः। तान् छात्रान् अत्रत्य छात्रान् अपि ते पाठितवन्तः। आहत्य सर्वेषां सहयोगेन एषः वर्गः सफलः जायमानः अस्ति। सर्वेभ्यः शुभकामनाः। पुनश्च अत्र आगतानां सर्वेषाम् अतिथीनां भूरि भूरि स्वागतं करोमि। धन्यवादः। इदानीं महानुभावानां फलैः स्वागतं कुर्मः।
संस्कृतभारत्याः सङ्घटनमन्त्रिणं श्रीमन्तं हिमांजय पालिवाल महोदयं प्रार्थयामि। मंचे उपस्थिताः माननीयाः राज्य सर्वकारस्य सांस्कृतिकमन्त्रिणः, वस्तुतः द्वित्रिराज्येषु संस्कृतमन्त्रिणः अपि भवन्ति, परं सांस्कृतिक यदस्ति तद् सांस्कृतिकस्य मूलं संस्कृते अस्ति, अतः वयं संस्कृतमन्त्री इति वक्तुं शक्नुमः। कारणं संस्कृतं नास्ति तर्हि सांस्कृतिकं कथं भवितुमर्हति। पुनः तस्य नाम संस्कृतभाषा देवभाषा इति कथ्यते, ईश्वरभाषा इति कथ्यते। इदानीं साक्षात् ईश्वरः अत्रैव अस्ति। अन्ये अस्माकम् अम्बेड्कर् विश्वविद्यालयस्य मन्ये कुलपतयः पङ्कजानी महोदयः, अस्माकं पाठ्यपुस्तकमण्डलस्य अध्यक्षाः नितिन पेथाणी महोदयः, अस्माकम् अध्यक्षाः डॉक्टर कृष्णप्रसाद नीलवा महोदयः, संस्कृतप्रेमिणः, 10 दिनानि ये संस्कृतसाधनां कृतवन्तः तादृशाः संस्कृततपस्विनः, सर्वेभ्यो नमो नमः। वयम् अस्माकं संस्कृतभारत्याः एकं प्रसिद्धम् उदाहरणमस्ति, वयं सर्वत्र वदामः, प्रशिक्षणानन्तरं संस्कृतशिक्षार्थीनां का स्थितिः भवति इति। पूर्वं कोऽपि एकः ज्येष्ठः आसीत्, तस्य समीपे एकं स्कूटर् यानम् आसीत्, स्कूटर्। तस्य स्कूटर् यानस्य समस्या द्वयम् आसीत्। का समस्या? प्रथमा समस्या, एकं तु स्टार्ट् न भवति। द्वितीया समस्या, स्टार्ट् भवति चेत् ब्रेक् न भवति, एषा समस्या। तथैव अस्माकमपि प्रशिक्षणवर्गे प्रथमदिने आगता, तदा संस्कृतसम्भाषणं न आसीत्, स्टार्ट् न भवति स्म। इदानीं स्टार्ट् अभवत् चेत् ब्रेक् न भवति। दस दिवसेभ्यः पूर्वं मुखे संस्कृतं न आसीत्, रक्ते संस्कृतम् आसीत्, पर 10 दिनानन्तरं रक्ततः संस्कृतं मुखे आगतं। साक्षात् देववाणी इति कथ्यते, देवभाषा मुखे आगता। अतः वयं सर्वे धन्याः, तादृशीं भाषां वयं वदामः, अतः वयं धन्यभूताः। काश्याम् एकः भिक्षुकः आसीत्। सः भिक्षुकः प्रतिदिनं भिक्षाटनं कृत्वा उदरपोषणं करोति स्म, भोजनं करोति स्म। दरिद्रः आसीत्। प्रतिदिनं गृहं गृहं गच्छति, भिक्षां याचयति, भोजनं करोति। एकस्मिन् दिने सः रुग्णः जातः इति कारणेन सः भिक्षाटनं कर्तुं न शक्तवान्। कतिचन दिनानि सः गन्तुं न शक्तवान्, अतः सः अत्यधिकरुग्णः। कतिचन दिनानन्तरं सः भिक्षुकः दिवङ्गतः, मृतः। परं यदा तस्य गृहे खननं कृतं, कतिचन जनाः प्रतिवेशिनः तस्य गृहे खोदनं कृतं। यदा खननं कृतं तदा तस्य भिक्षुकस्य गृहे धनस्य भण्डारः प्राप्तः। इदानीं सः तु भिक्षुकः, प्रतिदिनं भिक्षाटनं करोति, सः न जानाति अहं धनिकः। तर्हि केचन जनाः वदन्ति, न एषः धनिकः न, एषः भिक्षुकः इति। परं गृहे खननं कृतं, तदा धनस्य भण्डारः प्राप्तः। अतः केचन जनाः उक्तवन्तः, न एषः भिक्षुकः न, महाधनिकः इति। इदानीम् अस्माकं मनसि अपि एषः प्रश्नः अस्ति, किं सः धनिकः अस्ति वा अथवा भिक्षुकः अस्ति वा? धनं तो गृहे अस्ति, परं सः न जानाति। अस्माकं भारतेपि ज्ञानस्य भण्डारः गृहे अस्ति, परं वयं विश्वे भिक्षाटनं कुर्वन्तः स्मः, भिक्षां याचनां कुर्वन्तः स्मः। परम् अस्माकमपि स्थितिः भिक्षुकानाम् एव स्थितिः जाता अस्ति। वयं सर्वे भिक्षुकाः विश्वं गत्वा भिक्षाटनं कुर्वन्तः स्मः। भारते एव ज्ञानभण्डारः अस्ति इति ज्ञानं नास्ति। परं ज्ञानभण्डारः अस्ति इति ज्ञानं नास्ति, तस्य कारणं किं? ज्ञानभण्डारस्य कुञ्चिका संस्कृतं। संस्कृतं नास्ति इति कारणेन ज्ञानभण्डारस्य ज्ञानं नास्ति। ज्ञानभण्डारस्य ज्ञानं नास्ति इति कारणेन भारतं पूर्वं विश्वगुरुः आसीत्,
विश्वस्य मार्गदर्शनं करोति स्म, परम् इदानीं वयं वदामः था, इदानीं नास्ति। किमर्थम्? आसीत् यदा संस्कृतम् आसीत् तदा भारत विश्वगुरु आसीत्, विश्वस्य मार्गदर्शनं करोति स्म। संस्कृतं गतं तर्हि भारत विश्वगुरु नास्ति इति कथ्यते। पुनः विश्वः स्वीकारं करोति, विश्वः इच्छति भारत पुनः विश्वगुरु भवितुम् अर्हति, परम् अस्माकं जनानाम् इदानीं विश्वगुरु भवितुम् अस्माकं सज्जता नास्ति। कारणं विश्वगुरु आसीत् तर्हि ज्ञानबलेन आसीत्, ज्ञानपरम्परा कारणेन आसीत्। अस्माकं भारतस्य परम्परा द्वयम् आसीत्, एका ज्ञानपरम्परा, एका त्यागपरम्परा। ज्ञानपरम्परायाः स्रोतः मूलं संस्कृतम् आसीत्, वयं संस्कृतं त्यक्तवन्तः, अस्माकं भारतस्य ज्ञानपरम्परा नष्टा। तस्य कारणम् अस्माकं भारतस्य नामपि भारतम् इति अस्ति। भारतं, भायां रतं, भा इत्युक्ते प्रकाशः, प्रकाशः इत्युक्ते तस्य अपरं नाम ज्ञानं, ज्ञाने रतं। भारतस्य जनाः ज्ञाने रताः सन्ति, अतः एतस्य देशस्य नाम किम् अस्ति? भारतम्। इण्डियायाः कः अर्थः? इण्डियायाः कः अर्थः? अहं तो न जानामि, अहं तो भारतीयः, भारतस्य अर्थं जानामि। संस्कृतम् आसीत् अतः भारतम् आसीत्, अस्माभिः पुनः इण्डिया प्लस संस्कृतं बराबर भारतं करणीयमस्ति। तदर्थम् अस्माभिः संस्कृत भारती द्वारा प्रयत्न आरब्धा। संस्कृत में बोलिए, संस्कृत के बारे में नहीं। जनाः संस्कृत विषये सम्भाषणं कुर्वन्ति, संस्कृतस्य महत्त्वम् इति वर्णनं कुर्वन्ति, परं संस्कृते न वदन्ति। तदर्थं संस्कृत भारती द्वारा सम्भाषणम् आन्दोलनम् आरब्धम्। संस्कृत भारत्याः कार्यकर्तॄणाम् इच्छा आसीत्, हिमालयतः कोऽपि वदेत् भवतः नाम किम्? कन्याकुमारीतः उत्तरम् आगच्छेत्, मम नाम अन्ना इति। पञ्चविंशतिवर्षेभ्यः पूर्वं गुजरातेषु सङ्कल्पः स्वीकृतः आसीत्। इदानीं जम्मू कश्मीरतः प्रश्नं करोति भवतः नाम किं? कन्याकुमारीतः अपि उत्तरम् आगच्छति। धाङ्गध्रातः कोऽपि प्रश्नं करोति भवतः नाम किं? तर्हि वापी वलसाडतः अपि उत्तरम् आगच्छति मम नाम इति भाई इति। तादृशं परिवर्तनं वयम् आनीतवन्तः, तादृशं स्वप्नं दृष्टवन्तः, तद् वयं परिवर्तनं कृत्वा दर्शितवन्तः। तस्य मूलं कारणं किम्? 10 दिवसेषु पूर्वं जनाः संस्कृतं न वदन्ति स्म, 10 दिनानन्तरं संस्कृतं वदन्ति। तस्य कारणं किम्? अत्र संस्कृतस्य पाठनं संस्कृतमाध्यमेन पाठ्यते। किम् अस्माकं स्कूल् मध्ये संस्कृतं नास्ति? अस्ति। 6 कक्षातः 9 पर्यन्तं संस्कृतम् अस्ति। BA, MA, शास्त्री, आचार्य सर्वत्र संस्कृतम् अस्ति। 5 कोटि जनाः संस्कृतं पठन्ति, परं संस्कृतेन सम्भाषणं कर्तुं न शक्नुवन्ति। कारणं विद्यालये, महाविद्यालये, सर्वत्र विश्वविद्यालये वा संस्कृत विषयपाठनं भवति, संस्कृतपाठनं न भवति। संस्कृत कक्षा भवति, परं संस्कृतं न भवति। संस्कृत विद्यालयः भवति, परं संस्कृतं न भवति। संस्कृत महाविद्यालयः भवति, परं संस्कृतं न भवति। संस्कृत विश्वविद्यालयः भवति, परं संस्कृतं न भवति। कारणं संस्कृत मुखे नास्ति, केवलं पुस्तके अस्ति, ग्रन्थभाषा अस्ति। यस्मिन् भारते संस्कृत जनभाषा आसीत्, सर्वत्र संस्कृतेनैव व्यवहारः भवति स्म, संस्कृत माध्यमेन भवति स्म। इदानीं तस्मिन् भारते केवलं संस्कृत विषये वर्णनं भवति। वयं संस्कृतं त्यक्तवन्तः। तक्षशिला, नालन्दा इत्यादि विश्वविद्यालयाः आसन्, विश्वस्य जनाः अत्र आगत्य पठन्ति स्म। इदानीं भवन्तः वदन्ति संस्कृत माध्यमेन पाठनम् आसीत्, तर्हि प्रमाणं किम्? प्रमाणमिति पश्यामः तर्हि अस्माकं ये पाण्डुलिपिग्रन्थाः सन्ति, मेनुस्क्रिप्ट्स् सन्ति, 1800 सेञ्चुरी पर्यन्तं यत्किमपि वयं पश्यामः, 1800 सेञ्चुरी पर्यन्तं संस्कृतस्य पाठनं संस्कृतमाध्यमेन भवति स्म। तस्य कारणं किं? वयं पाण्डुलिपिग्रन्थान् पश्यामः, एकः पाण्डुलिपिग्रन्थः नास्ति यस्य अनुवादः अन्यभाषायाम् अस्ति। संस्कृतस्य अनुवादः संस्कृतमाध्यमेन एव अस्ति, अन्यभाषायां नास्ति। तर्हि एतस्य अर्थः 1800 सेञ्चुरी पर्यन्तं भारते संस्कृतस्य शिक्षणम्, इतिहासः भवतु वा, भूगोलं भवतु वा, रसायनं भवतु वा, अर्थशास्त्रं भवतु वा, सङ्गीतशास्त्रं भवतु वा, यः कोऽपि विषयः अस्ति, सर्वेषां विषयाणां पाठनं संस्कृतमाध्यमेन भवति स्म। परम् अनन्तरं विभिन्नानि कारणानि जातानि। ब्रिटिश् जनानां समये ब्रिटिश् पद्धतिः आनीता, अनुवाद पद्धति, व्याकरण अनुवाद पद्धति इति ब्रिटिश् जनाः अत्र आनीतवन्तः। संस्कृतस्य पाठनम् अन्यभाषाद्वारा पठिष्यति, व्याकरणमाध्यमेन भविष्यति। एषा पद्धतिः विदेशे तिरस्कृता।
परं भारते इदानीमपि संस्कृतशिक्षणे अनुवादपद्धतिः चलति, व्याकरण अनुवादपद्धतिः चलति, भाषापाठनं व्याकरणमाध्यमेन इति चलति। वस्तुतः भाषायाः पाठनं व्याकरणमाध्यमेन भवति। प्रथमं भाषा आगच्छति, अनन्तरं व्याकरणम् आगच्छति। बेल अग्रे अग्रे गच्छति, शकटयानं पृष्ठे भवति, न शकटयानम् अग्रे भवति, बेल पृष्ठे पृष्ठे भवति। एवं कथं भवितुमर्हति? तदर्थं संस्कृतभारती कार्यकर्तारः प्रयत्नं कुर्वन्तः सन्ति। इदानीं बहूनां मनसि प्रश्नः भवति, संस्कृतभारत्याः कार्यं किं, संस्कृतभारत्याः लक्ष्यं किं? तर्हि अहं तु तदेव वदामि, भगवद्गीतायां भगवान् कृष्णः उक्तवान्, कृष्णस्य यत् कार्यमस्ति, भगवान् कृष्णः स्वयम् उक्तवान्, मम त्रीणि कार्याणि। कानि कार्याणि? पवित्राणाय साधूनां, विनाशाय च दुष्कृताम्। इत्युक्ते प्रथमं भगवतः कृष्णस्य प्रप्रथमं कार्यं पवित्राणम्, अनन्तरं द्वितीयं कार्यं विनाशनं, तृतीयं कार्यं संस्थापनम् इति भगवत्कृष्णस्य त्रीणि कार्याणि। भगवान् कृष्णः गीतायां स्वयम् उक्तवान् कि मम एतानि त्रीणि कार्याणि। पवित्रतारणम् इत्युक्ते साधूनां रक्षणं करणीयं। तत्र जनमात्रं निर्दिष्टं नास्ति, एकः जनः साधु अस्ति, दाढी अस्ति, अतः तेषां रक्षणं करणीयम् इति भगवान् न उक्तवान्। साधूनाम् इत्युक्ते उत्तमानां विचाराणां, उत्तमानां संस्थानाम्, उत्तमानां जनानां रक्षणं करणीयम् इति भगवतः कृष्णस्य प्रप्रथमं कार्यं। विनाशनं, विनाशनम् इत्युक्ते ये धूर्ताः सन्ति, दुष्टाः सन्ति, केवलं जनमात्रनिर्देशः नास्ति, दुष्टानां नाशनं। दुष्टानाम् इत्युक्ते उत्तमाः ये श्रेष्ठविचाराः न सन्ति तेषां नाशनं करणीयं, याः उत्तमाः सन्ति तासां नाशः करणीयः, तादृशानां जनानां नाशं करणीयं। धर्मसंस्थापना करणीया, तृतीयं कार्यं धर्मसंस्थापना। धर्मसंस्थापना इत्युक्ते भगवान् कृष्णः एवं कदापि न उक्तवान् सर्वे भवन्तः गन्धवर्तिकां ज्वालयन्तु, धर्मस्य परिभाषां परिवर्तयन्तु। धर्मः इत्युक्ते प्रतिदिनं मन्दिरे पूजा करणीया, ओ बहु धार्मिकः न, प्रतिदिनं स्तोत्रं पठनीयं तर्हि बहु धर्मः न, अहं बहु धार्मिकः न, प्रतिदिनं स्तोत्रं पठनं करणीयं न, प्रतिदिनं स्तोत्रं पठति, गन्धवर्तिकां चालयति, परं बहिर्गत्वा तो धर्मविरुद्धं कार्यं करोति, तर्हि कथं धार्मिकः? धर्मः इत्युक्ते भगवान् कृष्णः उक्तवान् कर्तव्यं। मात्र धर्मः इत्युक्ते मातुः पूजा करणीया इति कथनं नास्ति, मातुः प्रति मम कर्तव्यं किं? तदा भगवतः कृष्णेन उक्तं केवलं पूजां करोतु, परं तस्याः वचनपालनं न करोतु इति न उक्तं। पितृधर्मः, पितुः प्रति मम कर्तव्यं किं? पितृधर्मः। सर्वत्र धर्मः, कुटुम्बधर्मः कः, पुत्रधर्मः कः, शिक्षकधर्मः कः, समाजधर्मः कः, वृत्तिधर्मः कः, वाणिज्यधर्मः कः, सर्वत्र धर्मः आनीतव्यः। सर्वत्र सर्वेषु क्षेत्रेषु धर्मस्य स्थापना करणीया इति भगवत्कृष्णस्य कार्यमस्ति। अतः तद् कार्यं संस्कृतभारती कुर्वती अस्ति। संस्कृतद्वारा पुनः भारते धर्मस्थापना करणीया,